नमस्ते। नमस्कार। ओम विघ्नेश्वराय प्रियाय मंगलाय सकलाय जगदिताय नारायणाय सूर्याय गौरीसुताय नमो नमस्ते। भण्डार देवतेभ्यो नमः नमस्करोमि नमो नमस्ते। अथ स्वस्तिवाचन। आज्ञा धरन्तु। विष्णोः कर्तव्यस्मिन् भरद्वाज गोत्रोत्पन्नः श्रीमान् श्री राधानाथ देव शर्माहं भरद्वाज गोत्रायाहं धर्मपत्न्याः मीना कुमारी देव्याः सपत्नीगोहं बोधखण्डी जागरि निवासीनं सर्वेषां भक्तजनानां कर्मकर्तृणां मनोभिष्ट सिद्धये धर्मार्थ कामोभक्ष्य चन्द्रफलप्राप्त्यर्थं भगवते इष्टदेवी जगज्जननी योगमाया स्वरूपिणी राजराजेश्वरी श्री श्री धनेश्वरी देव्याः चरणारविन्द प्रीतिपूर्वक तत्कृपालाभपूर्वकं नव्य भव्य नवीन प्रासाद पार्श्वदेवता दारदेवता चक्रादि जूपादि पिण्डिकादि नम्बजगन्मशिलानां प्राण प्रतिष्ठा भगवत्याः श्री श्री धनेश्वरी देव्याः मन्दिर प्रवेशार्थं प्रतिष्ठा कर्मणि ब्राह्मणाः स्वस्ति भवन्तु भवन्तु ब्राह्मणाः कर्मपूर्ति भवन्तु भवन्तु ब्राह्मणाः कर्मपुण्याः भवन्तु भवन्तु स्वस्ति स्वस्ति नो विश्ववेदाः स्वस्ति नो तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। स्वस्ति स्वस्ति स्वस्ति। ओम विभागरमण्य अनपारिणो भासनुगृहलुत्वा शुभगम सौभगायं पुरोहितमः पुरोहितव कर्मरुध्यतम कर्मरुध्यतम कर्मरुध्यतम। ओम पुनस्त्वादिया रुद्रावतवो संधन्तां पुनर्ब्राह्मणौ वसुदेवयज्ञं सत्यसंवेदवानस्य पूर्णग्रामः। ओम पूर्ण्याहम पूर्ण्याहम पूर्ण्याहम। चाउल।